ॐ वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। व्याकरणस्य पूर्वस्मिन् पाठे धातुसंज्ञाविधायकं सूत्रद्वयं भूवादयो धातवः सनाद्यन्ता धातवः इति आलोचितम्। तत्रैव उक्तं यत् पाणिनीयव्याकरणे याः संज्ञाः सामान्यतः बहुत्र प्रयुज्यन्ते तासां संज्ञानाम् एकत्र परिचयः भवति चेत् सौकर्यं भवति। अतः तानि सर्वाणि अथवा आवश्यकानि संज्ञासूत्राणि एकत्र आनीय अत्र पाठ्यन्ते। अत्रैव क्रमेण अग्रिमं सूत्रम् आयाति। विरामोऽवसानम् इति। विरामोऽवसानम् तत्र सर्वादौ पदच्छेदः नियमेन विरामः अवसानम् इति। विरामः अवसानम् अत्र संज्ञा संज्ञाप्रकरणे पठितं सूत्रम्। अतः संज्ञा इति एकं पदं सर्वत्र संज्ञासूत्रेषु अध्याहर्तुं शक्यं। संज्ञाप्रकरणे पठितत्वात् संज्ञा इति पदम् अध्याहार्यम् इति समस्या न भवति। अत्र विरामः इति संज्ञी एवञ्च अवसानम् इति संज्ञा अथवा विरामः इति संज्ञीपरम् अवसानम् इति संज्ञापरम् इत्यपि व्यवहारः कर्तुं शक्यते। विरामः संज्ञीपरम् अर्थात् इदं पदं संज्ञीपरम् इति एवं शास्त्रे बहुधा एवं शब्दप्रयोगः भवति। तस्मात् अवसानम् इति किम् इति संज्ञापरम् अर्थात् संज्ञीपरम् इत्यस्य अर्थः विरामः इति पदं संज्ञिनं बोधयितुम् अत्र उल्लिखितमस्ति। अवसानम् इति पदं संज्ञापरम् इत्यस्य अर्थः अवसानम् इति पदेन संज्ञा बोद्धव्या एवं। कः विरामः तर्हि अत्र? तर्हि विराम इति पदस्य द्वेधा अर्थः सम्भवति। विरम्यते अस्मिन् इति विरामः अथवा विरमणं विरामः। विरम्यते अस्मिन् इति विरामः इत्यस्य अर्थः अत्र अधिकरण व्युत्पन्नः विरामशब्दः। विरम्यते अस्मिन् यथा स्थीयते अस्मिन् इति स्थानम् इति। स्थीयते अस्मिन् इति स्थानम् तर्हि किम् अनेन बोध्यते? स्थानशब्दस्य कः अर्थः? यत्र स्थीयते अर्थात् यत्र गतिविरामः क्रियते तत् स्थानम् इति वक्तव्यम्। गतिविरामस्थलं स्थानम्। तद्वदत्र विरम्यते अस्मिन् इति यस्मिन् विरामः क्रियते। यस्मिन् विरामः क्रियते अथवा अत्र रोधः अभावः वा इति। तर्हि यत्र रोधः क्रियते स्थीयते इति स्थानं यथा उच्यते तथा यत्र विरम्यते स विरामः इति एकः अर्थः क्रियते। एवञ्च द्वितीयः अर्थः क्रियते विरमणं विरामः। विरमणम् इत्यस्य अर्थः वर्णोच्चारण अभावः। अर्थात् यथा वयम् एकं स्थलं पश्यामः।
राम इति शब्दात् सु प्रत्ययः युज्यते चेत् क्रमेण राम सु इत्यत्र उकारस्य इत्संज्ञा अनुबन्धकत्वात् लोपः रामस् इति भवति। तर्हि अत्र रामस् इति स्थिते सकारात् परं कस्यापि अपरस्य वर्णस्य उच्चारणं नास्ति। तस्मात् अयं यः उच्चारणाभावः, सकारात् परं कस्यापि वर्णस्य उच्चारणं नास्ति, अयम् उच्चारणाभावः अवसानम्, अयमेव विरामः, अस्य संज्ञा अवसानम् इति बोद्धव्यम्। अयम् अर्थः व्याकरणशास्त्रे आद्रियते, अयं गृह्यते। तस्मात् कोऽपि शब्दः गृहीतः यथा भवति इति एकं तिङन्तं पदम्। भवति इत्यत्र इकारात् परं कस्यापि वर्णस्य उच्चारणं नास्ति। तस्मात् अयम् उच्चारणाभावः एव अवसानसंज्ञकः भवति। अत्र एवं भवति इति शब्दात् परम् अवसानसंज्ञायाः किमपि फलं नास्ति, तस्मात् अत्र तथा न क्रियते। परन्तु यत्र फलमस्ति तत्र अवश्यं संज्ञा भवति। फलं नास्ति चेत् संज्ञा यदि कश्चित् कर्तुमिच्छति संज्ञां, तर्हि सः कुर्यान्नाम। एवमत्र वर्णानाम् उच्चारणस्य अभावः एव अवसानसंज्ञकः भवति इति बोद्धव्यम्। एवं विरामोऽवसानम् इति सूत्रस्य अर्थः भवति। ततः परं सूत्रमायाति परः सन्निकर्षः संहिता इति। अत्र अस्मिन् सूत्रे सर्वत्र पदविच्छेदः अस्ति एव। परः इति एकं पदं प्रथमान्तं, सन्निकर्षः इत्यपि प्रथमान्तं पदं, संहिता इत्यपि प्रथमान्तं। तत्र परः सन्निकर्षः इति पदद्वयं संज्ञिनं बोधयितुम् आगतम्। संज्ञिपरम् इति वक्तुं शक्यते पदद्वयं। संहिता इति पदं संज्ञापरम्, अर्थात् संहिता इति संज्ञा कर्तव्या अस्ति। कस्य संज्ञा इति चेत् परः सन्निकर्षः यः तस्य संहिता इति संज्ञा इति अर्थः अत्र आयाति। संज्ञा प्रकरण प्रस्तावात् अत्र संज्ञा इति पदम् अध्याहार्यं चिन्ता नास्ति। तस्मात् एवं रूपेण अत्र परः सन्निकर्षः संहिता इति पदच्छेदः कथञ्चित् प्रदर्शयितुं शक्यः। सन्निकर्षः इत्यस्य कः अर्थः? सन्निकर्षः इत्यस्य अर्थः सामीप्यम्। सामीप्यम् कस्य सामीप्यं भोः? अत्र किं शास्त्रमस्ति? अस्माकं प्रकृते किं शास्त्रं चेत् व्याकरणम्। यतोहि परः सन्निकर्षः संहिता, तर्हि परः सन्निकर्ष इत्यस्य अर्थः सामीप्यं। तर्हि सर्वादौ प्रश्नः उदेति कस्य केन सामीप्यं? तर्हि अत्र प्रश्नः कर्तव्यः भवति, किं शास्त्रमस्ति? व्याकरणशास्त्रम्। व्याकरणशास्त्रे कस्य आलोचना भवति? पदानां निर्माणम् अथवा पदसिद्धिः, पदानां सिद्धिः अत्र क्रियते सामान्यतः। साधुपदज्ञानार्थमेव व्याकरणम् आगतं। तस्मात् साधुपदनिर्माणं व्याकरणस्य कार्यम्। तर्हि पदं किम् इति चेत् पदविषये अस्माभिः सामीप्यं कर्तव्यं भवेत्। यद्विषये अत्र चेत् गृहनिर्माणे किम् आवश्यकं भवति? इष्टिकाः, वालुकाः, जलम्। पदानां सिद्धिः अत्र अस्मिन् शास्त्रे क्रियते, तस्मात् अत्र पदविचारः भवति। तर्हि सामीप्यं कस्य भवेत्? पदानां सामीप्यम्। एकं पदमुच्चारितम् अपरं पदमुच्चारितं, तयोः सामीप्यम् अत्र कथञ्चित् वक्तुं शक्यं। सामीप्यमपि अत्र पदसामीप्यम् इत्यस्य अर्थः भवति पूर्वपदस्य अन्तिमः वर्णः उत्तरपदस्य च प्रथमवर्णः। यथा अत्र
ग्रामं गच्छति इति यदि वाक्यसमूह पदसमूहं स्वीकुर्मः तर्हि पूर्वपदं ग्रामम् इति, गच्छति इति उत्तरपदं, तर्हि पदद्वयं समीपम् अस्ति इत्यस्य अर्थः कः भवति? तर्हि वस्तुतः पूर्वपदस्य अन्तिमः वर्णः, उत्तरपदस्य च प्रथमः वर्णः, तर्हि पूर्वपदस्य अत्र ग्राम ततः परम् अस्ति मकारः ग्राम, एवम् अयं गकारः ततः परं यदि एवं वयं किञ्चित् विच्छिद्य लिखामः तर्हि गकारः वर्तते। म ग इति अनयोः एव सामीप्यं भवति। तस्मात् वक्ता यत्किमपि कुर्यात् तथापि केषां सामीप्यं कर्तुं शक्नोति चेत् द्वयोः वर्णयोः, पदयोः सामीप्यं भवति चेदेव अन्ततो गत्वा पूर्वपदस्य अन्तिमः वर्णः उत्तरपदस्य च प्रथमः वर्णः इति अनयोः एव सामीप्यं भवति। एवञ्च तत् सामीप्यम् उच्चारणे, लेखने सामीप्यम् इति वक्तुं न शक्यते। लेखनं तु केवलं प्रकटनं वर्तते। यद् वाचा उच्यते तस्य चिह्नद्वारा प्रकटनं लेखनं भवति। तस्मात् लेखने सामीप्यं वक्तुं न शक्यते। लेखने सामीप्यं तथा वक्तुः वचने सामीप्यम् अस्ति, तत् प्रकटनाय लेखने किञ्चित् व्यवस्था क्रियते, परन्तु सामीप्यं तु उच्चारणे एव। तस्मात् उच्चारणे द्वयोः वर्णयोः सामीप्यम्। अधुना सन्निकर्षः इत्यस्य अर्थः द्वयोः वर्णयोः सामीप्यम् इति आगतम्। तर्हि कियत् सामीप्यं भोः? तर्हि तत्र उक्तं परः सन्निकर्षः इति। परः सन्निकर्षः तर्हि अर्थात् परं सामीप्यं। परम् इत्यस्य कः अर्थः? यतः अधिकं सामीप्यं नैव भवति, सीमा काष्ठा, तर्हि परम् इत्यस्य अर्थः अतिशयितं। तस्मात् अतिशयितः सन्निधिः इत्येवं रूपेण अर्थः तत्र व्याकरणशास्त्रे कृतः द्रष्टुं शक्यते। अतिशयितः, इतः इतोपि अधिकं सामीप्यं न सम्भवति, अर्थात् यावत् शक्यं सामीप्यं। तर्हि कियत् सम्भवति इत्यपि प्रश्नः उदेति। कश्चित् एकः जनः वदेत् मम तु दृष्ट्या एवं सामीप्यं वर्तते, अपरः वदेत् तथा, तर्हि मतभेदाः भवेयुः। तर्हि कियत् सामीप्यं भोः? तस्मात् तद्विषये अपि किञ्चित् विचारः कर्तव्यः अस्ति। यथा स्वरस्य यदि उच्चारणं कर्तव्यं, यथा अ इति स्वरः अस्ति, तर्हि अस्य सामान्यतः ह्रस्वम् उच्चारणं वर्तते, परन्तु वयं अ इति एवं रूपेण अधिककालम् उच्चारणं कर्तुं शक्नुमः। एकम् अत्र तत्प्रदर्शनाय किमपि एकं विशिष्टं चित्रं व्यवह्रियते, तत् किञ्चित् पश्यामि लभ्यते चेत्। तर्हि अ इत्यस्य उच्चारणं अ इति एवं रूपेण कर्तुं शक्यते। अर्थात् अ इति वर्णस्य उच्चारणं यावत् सम्भवं प्रदीर्घं कर्तुं शक्यम्। आ तस्यापि आ इति अधिककालम् उच्चारणं कोऽपि कर्तुं शक्नोति, यद्यपि तत् तथा इष्टं नास्ति, आवश्यकम् अपि न भवति, परन्तु कर्तुं तु शक्यते। एवञ्च एकस्य स्वरस्य उच्चारणं स्वयम् एव व्यञ्जनं विना, अपरं स्वरं विना अपि कर्तुं शक्यते। परन्तु अत्र इदं चिन्तनीयं, यथा क इति एकं व्यञ्जनम् उच्चारणीयमस्ति, केवलं व्यञ्जनं। क इति व्यञ्जनस्य उच्चारणम् अस्माभिः स्वरं विना नैव कर्तुं शक्यते। यदा वयं क इति वदामः तत्रापि अयम् अ इति वर्णः अस्ति एव, उच्चारणे एव अस्ति, केवलं लेखने न, उच्चारणे एव अस्ति। अकारं विना क इति वक्तुं नैव शक्यते। तस्मात् किं क्रियते? वस्तुतः व्यज्यते, स्वरसाहाय्यम् आदाय प्रकट्यते सः तद्व्यञ्जनं। व्यञ्जनशब्दस्य अर्थयो वर्तते व्यज्यते, स्वरसाहाय्यम् आदाय व्यज्यते अथवा प्रकट्यते, तदेव व्यञ्जनं भवति।
अर्थात किं तत् किं व्यञ्जनमिति चेत् स्वरसाहाय्येन यस्य उच्चारणं भवति। व्यञ्जनस्य उच्चारणं स्वरं विना नैव भवति। स्वरस्य साहाय्यं द्विविधं स्वीक्रियते। ककारात् परम् अकारः अथवा यः कोऽपि स्वरः योजयितुं शक्यते, अथवा ककारात् पूर्वं योजयितुं शक्यते। तर्हि अत्र क इति एवं रूपेण अथवा अक् इति रूपेण, तत्र यदि वयम् एकं स्थलं स्वीकुर्मः क इति, तत्रापि यदि एवं चिन्त्यतां क इत्यस्य इत्यत्र क इति प्रदीर्घकालम् उच्चारणं कर्तव्यं चेत् आदौ क ध्वनिः श्रूयते, क वर्णस्य ध्वनिः आदौ श्रूयते, परन्तु ततः परम् अ इत्येव, क अग्रे तु अकारः एव श्रूयते। तस्मात् अत्र एवं प्रयासः कर्तव्यः, प्रदीर्घकालं ककारस्यैव ध्वनिः श्रोतुं शक्यः। तर्हि तथा सम्भवति वा? तथा नैव सम्भवति। तत्रापि अकारः एव वर्तते, एवञ्च एवं रूपेण यः वर्णः भवेत् सः ककारः न वक्तुं शक्यः। तस्मात् व्यञ्जनस्य उच्चारणम् अत्र क इति एकं स्थलम्, अक् इति स्थलम्, अत्र अक् इति कर्तुं शक्नुमः, परन्तु अक् एवं कर्तुं शक्यते वा? अर्थात् केवलं व्यञ्जनस्य उच्चारणम् अधिककालम् इच्छानुसारं वयं कर्तुं शक्नुमः वा? केवलं व्यञ्जनस्य उच्चारणं स्वरसाहाय्यं गृहीतं चेदपि स्वरं विना तु उच्चारणमेव न सम्भवति। स्वरस्य साहाय्यं गृहीतं चेदपि व्यञ्जनस्य उच्चारणं व्यक्तिभेदेन, मनुष्यभेदेन तत् अधिककालं न्यूनकालं वा कर्तुं शक्यते नैव, तथा न सम्भवति। अत्र यत् ककारस्य यद् उच्चारणं वर्तते तस्य कृते यावान् कालः अपेक्षितो भवति सः अर्धमात्रिकः इति वक्तव्यम्। अर्धमात्रिकः कालः। अयम् अर्धमात्रिकः कालः पुरुषनिर्भरः नास्ति, उच्चारणकर्तृभेदेन न भिद्यते। अयं तु तस्य सांसिद्धिकः स्वाभाविकः कालः वर्तते। तस्मात् अयं कालः अर्धमात्रिकः इति वक्तव्यम्। इतः द्विगुणितः कालः भवति चेत् एकमात्रिकः। अयम् एकमात्रिकः कालः, एका मात्रा यस्य सः कालः एकमात्रिकः, तस्य नाम भवति ह्रस्वः इति अस्माभिः स्वरप्रकरणे आलोचितमपि वर्तते वस्तुतः। तथापि अत्र एतत् प्रकरणसौकर्यार्थम् अत्र किञ्चित् उपस्थाप्यते। अर्धमात्रा का उच्चारणकालस्य आवश्यकी या आवश्यकं यत् परिमाणं सा अर्धमात्रा सा का इति अत्र बोधयितुं चेष्टितं। तर्हि अत्र व्यञ्जनस्य उच्चारणस्य कृते अर्धमात्रिकः कालः आवश्यकः भवति। तर्हि अर्धमात्रिकः कालः कः इति अधुना अवगतम् इति मन्ये। द्वयोः वर्णयोः मध्ये यत्किमपि तत् व्यञ्जनं भवतु, स्वरः वा भवतु, तद् इदम् अस्माकम् उदाहरणस्थलं वर्तते, ग्रामं गच्छति इति। अस्मिन् उदाहरणे अत्र एकः वर्णः उच्चारितः चेत् ततः अव्यवहितोत्तरम् अर्थात् व्यवधानं विना, विलम्बं विना अपरः वर्णः उच्चारणीयः। तथापि मकारस्य उच्चारणं कृतं चेत् मकारस्य उच्चारणस्य कृते मुखे ओष्ठयोः प्रयोगः कर्तव्यः भवति। ततः परं गकारस्य उच्चारणं कर्तव्यमस्ति, ग्रामं गच्छति। तर्हि गकारस्य उच्चारणस्य कृते कण्ठस्य प्रयोगः कर्तव्यः वर्तते। उपूपधमानीयानाम् ओष्ठौ अकुह विसर्जनीयानां कण्ठः इति एवम् उच्चारणस्थानानि सन्ति। तस्मात् मकारस्य उच्चारणस्थानम् ओष्ठौ, गकारस्य उच्चारणस्थानं कण्ठः। तर्हि मकारस्य उच्चारणं समाप्तं चेदेव गकारस्य उच्चारणस्य आरम्भः भवति। तस्मात् एकत्र ओष्ठयोः यद् मेलनं वर्तते तस्य त्यागः कर्तव्यः।
गकारस्य उच्चारणस्य कृते कंठस्य आकुञ्चनं कर्तव्यम् इति प्रयत्नस्य कृते कालव्यवधानम् अपेक्षितं भवति, तद्विना तन्न संभवेत्। अर्थात मकारस्य गकारस्य च उच्चारणं युगपत् न कर्तुं शक्यते, युगपत् इति एककालं नैव कर्तुं शक्यते। तस्मात् मकारात् परं गकारस्य उच्चारणस्य कृते किञ्चित् कालिकं व्यवधानं भवति। तद्व्यवधानं यथा वा प्रयत्नः क्रियताम् तर्हि तद्व्यवधानम् अर्धमात्रिकम् एव भवेत्, ततः न्यूनं न भवति। अर्धमात्रिकं व्यवधानं द्वयोः वर्णयोः मध्ये कियद् व्यवधानं भवेत् तर्हि तद् अर्धमात्रिकम्, ततः न्यूनं न कर्तुं शक्यते इति वैयाकरणाः वदन्ति। यदि कश्चित् प्रयत्नं कुर्यात् तद्भिन्ना कथा, सा भिन्ना कथा, परन्तु वैयाकरणाः वदन्ति द्वयोः वर्णयोः परः सन्निकर्षः अत्यन्तं सामीप्यं भवति चेत् तत्र द्वयोः वर्णयोः मध्ये न्यूनातिन्यूनम् अर्धमात्रिकं व्यवधानं तु भवत्येव, ततः अधिकं नैव सम्भवति। ततः न्यूनं व्यवधानं न सम्भवति, अधिकं तु सम्भवति एव यावद्वा क्रियताम्। तर्हि यदा द्वयोः वर्णयोः मध्ये अर्धमात्रिकं व्यवधानं भवति तर्हि तत्र परं सामीप्यम् अथवा परः सन्निकर्षः अस्ति इति बोद्धव्यम्। एवञ्च अयमेव परः सन्निकर्षः संहिता इति वक्तव्यम्। संहिता इत्यस्य कृते सन्धिः इत्यपि अपरः शब्दः व्यवहर्तुं शक्यते, व्यवह्रियते च, संहिता एव सन्धिः। तस्मात् परः सन्निकर्षः इत्यस्य अर्थः परं सामीप्यं, तच्च अर्धमात्रिकं द्वयोः वर्णयोः मध्ये, ततः न्यूनं न सम्भवति, ततः अधिकम् अस्ति चेत् अर्धमात्राधिकं व्यवधानं यदि द्वयोः वर्णयोः मध्ये वर्तते तर्हि तत्र परः सन्निकर्षः नास्ति, तस्मात् तत्र संहिता अथवा सन्धिः नास्ति। इदञ्च सामीप्यं द्वयोः स्वरयोः अपि भवितुम् अर्हति। इकारात् परम् अकारः स्थापितः तर्हि यथा एकम् उदाहरणम् इति अपि इति, अत्र तकारात् परं यः इकारः वर्तते ततः परं यः अकारः वर्तते, द्वयोः सामीप्यम् आनेतुं शक्यते। एवञ्च द्वयोः व्यञ्जनयोः अपि भवितुम् अर्हति। तद् ग्रामात् गच्छति इति यदि स्वीकुर्मः तर्हि दकारात् परं गकारः वर्तते, यदि वयम् इच्छामः तर्हि अत्र द्वयोः सामीप्यं कर्तुं शक्नुमः, अर्धमात्रिकम् एव भवेत्। स्वरव्यञ्जनयोः अपि सामीप्यं भवितुम् अर्हति। यथा रामाद् इति एकं पदं स्वीकुर्मः, अत्र र इति वर्णः वर्तते, ततः परम् आ इति वर्णः, ततः परं म इति वर्णः, ततः परं पुनः आकारः, ततः परं पुनः दकारः। तर्हि अत्र र आ इति अनयोर्मध्ये अर्धमात्रिकं व्यवधानम् अस्ति, अतः एव इदं पदं भवति, अन्यथा रामाद् इति उच्चारणम् एव न सम्भवेत्। तस्मात् अत्र र आ इति अनयोर्मध्ये अर्धमात्रिकं व्यवधानम्, आ म इति अनयोर्मध्ये अर्धमात्रिकं व्यवधानं, पुनः म आ इति अनयोर्मध्ये अर्धमात्रिकं व्यवधानम्, आ द इति अनयोर्मध्ये अपि अर्धमात्रिकं व्यवधानं। तस्मात् अत्र सर्वत्र सन्धिः वर्तते, संहिता वर्तते इति बोद्धव्यम्। एवञ्च अत्र सामीप्यमेव संहिता, परः सन्निकर्षः एव संहिता। तत्र संहिता भवति चेत् कदाचित् पूर्ववर्णस्य परवर्णस्य अथवा द्वयोः वर्णयोः किञ्चित् परिणामः भवति नापि भवति। तर्हि यदा परिणामः भवति तदा सामान्यतः जनाः वदन्ति अत्र संहिता वर्तते, सन्धिर्वर्तते, परन्तु तथा नास्ति। संहिता इत्यस्य अर्थः सामीप्यमेव। यथा अत्र अस्माभिः रामात् इति यद् उदाहरणं दृष्टम्, अत्र सामीप्यमस्ति, परन्तु सामीप्यवशात् वर्णेषु कोऽपि परिणामः नास्ति। तर्हि परिणामस्तु सामीप्यवशात् भवति। यदि परिणामः नास्ति तर्हि तत्र सामीप्यं नास्ति इति वक्तुं न शक्यते। सामीप्यमेव सन्धिः, परिणामस्तु सामीप्यवशात् भवति। तस्मात् परन्तु यत्र परिणामः नैव भवति तस्य अस्माभिः आलोचना न क्रियते। अस्माभिः किम् आलोच्यमस्ति? परः सन्निकर्षः संहिता अथवा सन्धिप्रकरणे अस्माभिः किम् आलोच्यं भवति? सामीप्यं भवति चेत् कः परिणामः भवति?
इत्येव अस्माकं चिन्ताविषयः। परिणामः न भवति चेत् अस्माभिः चिन्ता नैव कर्तव्या भवति। तस्मात् परिणामविषये एव सर्वदा आलोचना भवति। अतः जनाः वदन्ति यत् अत्र सन्धिः नास्ति, अत्र सन्धिः अस्ति, परन्तु सामीप्यं भवति चेत् सन्धिः अस्ति एव, सामीप्यं नास्ति चेत् सन्धिर्नास्ति। सर्वत्र सामीप्यं भवति अथवा संहिता भवति चेत् परिणामः भवेदेव इति नियमः नास्ति। परन्तु अस्माभिः परिणामस्यैव तत्र पठनं क्रियते। यत्र परिणामः न भवति तस्य पठनस्य आवश्यकता न भवति। तर्हि एवं रूपेण अत्र परः सन्निकर्षः संहिता इति सूत्रस्य इयम् आलोचना वर्तते। अत्र इतोपि किमपि आलोच्यं चेत् संहिता कुत्र कुत्र संहिता प्रदेशाः के, परन्तु तद् अस्य सूत्रस्य आलोचना विषयः नास्ति। सन्धिप्रकरणस्य आरम्भः भवति चेत् तस्य आलोचना कर्तुं शक्यते। तत्र एकः श्लोकः भवति, संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते इत्येवं रूपेण एकः श्लोकः वर्तते। संहिता कुत्र भवति? एकपदे संहिता नित्या, धातूपसर्गयोर्मध्ये संहिता नित्या, समासे अपि संहिता नित्या, वाक्ये विवक्षया भवितुमर्हति। अर्थात् त्रिषु स्थलेषु संहिता कर्तव्या एव भवति। वक्त्राधीना संहिता नास्ति, यः वक्ता वर्तते तदधीना इयं नास्ति, वक्त्रधीना। एवञ्च परन्तु वाक्ये यः वक्ता वर्तते तदधीना अर्थात् विवक्षाधीना। वक्तुः इच्छा विवक्षा, यः वदति स वक्ता, तस्य इच्छा विवक्षा। तर्हि वक्तुः इच्छा विवक्षा, विवक्षाधीना संहिता अर्थात् वक्ता इच्छति चेत् संहिता भवितुमर्हति, वक्ता नेच्छति चेत् संहिता नापि भवेत्। अयं तस्य श्लोकस्य लघीयान् अर्थः वर्तते, संक्षेपेण उक्तः। एतावता परः सन्निकर्षः संहिता इति सूत्रस्य आलोचना समाप्तिम् अगात्। ओम्।